अथ किरातार्जुनीये पञ्चदशः सर्गः। अथ भूतानि वार्त्रघ्ना शरेभ्यस्तत्र तत्रसुः भेजे दिशः परित्यक्तो महेश्वासा च साचमुः अपश्यद्भिरिवेशानं रणान्निववृते गणैः मुह्यत्येव हि कृच्छ्रेषु सम्भ्रमज्वलितं मनः खण्डिता संशया तेषां पराङ्मुखतया तया आविवेश कृपाकेतौ कृतोच्चैर्बानरं नरम् आस्थामालम्ब्य नीतेषु वशं क्षुद्रेश्वरातिषु व्यक्तिमायाति महतां माहात्म्यमनुकम्पया सासिः सासुसूः सासो येया ययः ललौ लीलां ललो लोलः शशि शशिशुषीः शशन् त्रासजिह्वं यतश्चैतान् मन्दमेवान्वियायसः नातिपीडयितुं भग्नानिच्छन्ति हि महौजसः अथाग्रे हसता साचिस्थितेन स्थिरकीर्तिना सेनान्याते जगदिरे किञ्चिदायस्तचेतसा मा बिहासिष्टसमरं समरन्तव्यसंयतः क्षतं क्षुण्णासुरगणैरगणैरिव किं यशः विवस्वदं सुसंश्लेष द्विगुणीकृततेजसः अमीबो मोघमुद्गूर्णा हसन्तीव महाशयः वने वने वनसदां मार्गमुपेयुषां वाणैर्वाणैः समासक्तं शङ्केशं केन शाम्यति पतितोत्तुङ्गमाहात्म्यैः संहृतायतकीर्तिभिः गुर्वीं कामापदं हन्तुं कृतमावृत्तिसाहसम् नासुरोऽयं न वा नागो धरसंस्थो न राक्षसः नासुखोऽयं न वा भोगो धरणिस्थो हि राजसः मन्दमस्यन्निशुलतां घृणया मुनिरेषभः प्रणुदत्यागतावज्ञं जघनेषु पशूनिव नो ननुन्नो नुन्नेनो ननु नुन्नो नुन्नो ननुन्नेनो नानेनानुन्ननुन्ननुत् वरं कृतध्वस्तगुणादत्यन्तमगुणः पुमान् प्रकृत्या इह मणिः श्रेया नालङ्कारश्च्युतोपलः स्यन्दनानो चतुरगाः सुरेभाविपत्तयः स्यन्दनानो चतुरगाः सुरेभाविपत्तयः भवद्भिरधुना राति परिहापितपौरुषैः हृदैरिवार्कनिष्पीतैः प्राप्तः पङ्को दुरुत्तरः वेत्रशाककुजे शैले लेशैजे कुकशात्रवे
यात किं विदिशो जेतुं तुं जेषो दिवि किं तया अयम्बः क्लैब्यमापन्नान् दृष्टपृष्ठानरातिना इच्छतीशश्च्युताचारान् दारानिव निगोपितुम् ननुहो मथनाराघो घोरानाथमहो नुन तयदा तवदा भीमा माभीदावतदायत किं त्यक्तापास्तदेवत्व मानुष्यकपरिग्रहैः ज्वलितान्यगुणैर्गुर्भिः स्थिता तेजसि मानिता निशिता सिरतो भीको न्येजते मरणारुचा सारितो न विरोधिनः स्वाभासो भरवानुत तनुवारभसो भास्वानधीरो विनतो रसा चारुणा रमते जन्ये को भीतो रसिताशिनी बिभिन्नपातिताश्वीय निरुद्धो रथवर्त्मनि हतद्विपनगष्ट्यूत रुधिराम्बुनदाकुले देवकानिनिकावादे बाहिका स्वस्वकाहिबा काकारे भवरे काका निस्वभव्यभस्वनी प्रनृत्तशबबित्रस्त तुरगाक्षिप्तसारथौ मारुता पूर्णतूणीर विकृष्टहतसादिनी सा सत्वारतिदे नित्यम् सदरामर्शनाशिनी त्वराधिककसंनादे रमकत्वमकर्षति आसुरे लोकवित्रास विधायिनी महाहवे युष्माभिरुन्नतिं नीतं निरस्तमिह पौरुषम् इति शासति सेनान्यां गच्छतस्ताननेकधा निषिध्य हसता किञ्चित्तस्थे तत्रान्धकारिणा मुनीषु दहना तप्ताल्लज्जया निबिभृत्सतः शिवः प्रह्लादयामास तान्निषेधहिमाम्बुना दूनास्तेरिवला दूना निरेभा बहुमेनिरे भीताः शितशराभीताः शङ्करं तत्र शङ्करम् महेषु जलधौ शत्रोर्वर्तमाना दुरुत्तरे प्राप्य पारमिवेशानम् आशश्वासोपताकिनी सौबभाररणापेताम् चमूं पश्चादवस्थिताम् पुरः सूर्यादुपावृत्ताम् छायामिव महातरुः मुञ्चती शेषराञ्जिष्णौ पिनाकस्वनपूरितः दध्वान ध्वनयन्नाशाः स्फुटन्निव धराधरः तद्गणाददृशुर्भीमम् चित्रसंस्था इवाचलाः विस्मयेन तयोर्युद्धम् चित्रसंस्था इवाचलाः परिमोहयमाणेन शिक्षालाघवलीलया
जैष्णवीभिशिखश्रेणी परिजर्हे पिनाकिना अवद्यन् पत्रिणः शम्भोः सायकैरवसायकैः पाण्डवः परिचक्राम शिक्षया रणशिक्षया चारचुञ्चुश्चिरारेचि चञ्चच्चीररुचारुचः चचार रुचिरश्चारु चारैराचारचञ्चुरः स्फुरत् पिशङ्गमौर्वीकम् धुनानः स बृहद्धनुः धृतोल्कानलयोगेन तुल्यमंशुमता बभौ पार्थबाणाः पशुपते राबभ्रुर्विशिखाबलीम् पयोमुच इवारन्ध्राः सावित्रीमंशु संहतिम् शरवृष्टिम् विधूयोर्बीमुदस्ताम् सव्यसाचिना रुरोध मार्गणैर्मार्गम् तपनस्य त्रिलोचनः तेन व्याते निरे भीमा भीमार्जनफलाननाः नानुकम्प्य विशिखाः शिखाधरजवाससः द्युवियद्गामिनी तारसम्रावविहतश्रुतिः हैमीषु मालाशु शुभे विद्युतामिव संहतिः विलङ्घ्य पत्रिणाम् पङ्क्तिम् भिन्नः शिवशिलीमुखैः ज्यायो वीर्यम् समाश्रित्य न च कम्पे कपिध्वजः जगति शरणे युक्तो हरिकान्तः सुधासितः दानवर्षीकृताशंसो नागराज इवा बभौ विफलीकृतयत्नस्य क्षतबाणस्य शम्भुना गाण्डीवधन्वनः खेभ्यो निश्चचार हुताशनः सपिशङ्गजटाबलिः किरन्नुरुतेजः परमेण मन्युना ज्वलितौषधिजातवेदसा हिमशैलेन समं विदिद्युते शतशोभिशिखानवद्यते भृशमस्मै रणवेगशालिने प्रथयन्ननिवार्य वीर्यताम् प्रजिघायेषु मघातुकम् शिवः शम्भोर्धनुर्मण्डलतः प्रवृत्तम् तम् मण्डलादंशुमिवांशुभर्तुः निवारयिष्यन् विदधे सिताश्वः शिलीमुखच्छायवृताम् धरित्रीम् घनम् विदार्यार्जुनबाणपूगम् ससारबाणो युगलोचनस्य घनम् विदार्यार्जुनबाणपूगम् ससारबाणो युगलोचनस्य रुजन् परेषून् बहुधाशुपातिनो मुहुः शरौघैरपवारयन् दिशः चलाचलोऽनेक इव क्रियावशान् महर्षिसङ्घैर्बुबुधे धनञ्जयः विकाशमीयुर्जगतीशमार्गणा
विकाशमीयुर्जगतीशमार्गणाः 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 सम्पश्यताम् इति शिवेन वितायमानम् लक्ष्मीवतः क्षितिपतेस्तनयस्य वीर्यम् अङ्गान्यभिन्नमपि तत्त्वविदाम् मुनीनाम् रोमाञ्चमञ्चिततरम् बिभराम् बभूवुः इति भारविकृतौ किरातार्जुनीये महाकाव्ये 15 सर्गः।